हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनम्। अस्तु, अग्रे अत्र अध्यायस्य अन्ते अत्र पूर्तिवाक्यम् इत्येतदेकम् अस्ति। एतद् वस्तुतः प्रति अध्यायं वयम् अन्ते वयं द्रष्टुं शक्नुमः। एतत् पूर्तिवाक्यम् अथवा तथा उच्यते। एकवारं पठामः, अनन्तरम् एकवारम् अर्थमपि पश्यामः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। अत्र पदच्छेदः अनावश्यकः इति मन्ये। एकवारम् एतद् स्मरामः। एतादृशवाक्यमेव सर्वेषु अध्यायेषु भवति। यदि एकवारं वयं तत् पठामः तद् सर्वत्र तादृशः एव अर्थः स्वीकरणीयः भवति। अग्रे अपि एकवारं वयं पठामः। अत्र ॐ तत् सत् इति, अत्र ॐ तत् सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु, एतद् पृथक् पृथक् पदानि भवन्ति। एतानि सर्वाणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगः नाम प्रथमः अध्यायः। अस्तु, इदानीम् अत्र पदपरिचयं वस्तुतः वयं जानीमः एव। अत्र ॐ तत्सत् इत्यत्र एतत् पदत्रयं वर्तते। अत्र वस्तुतः पदत्रयमपि ईश्वरपर्यायशब्दाः एव भवन्ति, तथा स्वीकर्तुं शक्नुमः। ॐ तत् सत् इति वस्तुतः अयं विषयः तत्र 17 अध्याये वयं विस्तरेण वयं पठिष्यामः। अत्र तु ॐ तत् सत् इत्यनेन ईश्वरः इति चिन्तयामः। तथा अन्यत् किञ्चित् दीर्घं गच्छामश्चेत् ॐ तत् सत्, सत् इत्यनेन सत् स्वरूपं ब्रह्मस्वरूपम् इति अर्थः गम्यते। अत्र सत् इत्यनेन यस्य सत्त्वं वर्तते तत् सत्, one which has the existence, तत् सत् इति उच्यते। one which has existence is sat. The existence means it's a real existence, not just what we perceive with our indriyas. It is the real existence which is beyond our perception. Okay, that is sat. So tat sat means yasya sattvam vidyate tat sat. It is satyam, tadeva satyam vartate iti artha. Atra tat sat, now that is the truth, or that is the real existence. Om tat sat iti artha. Atra om iti pranavavakyam pranama shabdah vartate. So om tat sat iti उक्तमस्ति। कुत्र उक्तमस्ति? श्रीमद्भगवद्गीतासु तथा अर्थः। अत्र अथवा ओम तत्सत् इति वदन्त्यां भगवद्गीतायाम् अथवा वदन्तीषु भगवद्गीतासु तथा अर्थः। इत्युक्ते अत्र भगवद्गीता शब्दः अस्ति, तत्र अयं विषयः उक्तः अस्ति इत्यपि अर्थः गम्यते। ओम तत्सत् इति भगवद्गीतायाम् उक्तम् अस्ति, तथा अर्थः गम्यते। तथा अपरः अर्थः कश्चन भवति। ओम तत्सत् इत्यनेन अस्माभिः पूर्वम् एकः अध्यायः पठितः, तेषु अथवा तस्मिन् अध्याये यः कोऽपि दोषः अस्माभिः कृतः, इत्युक्ते पददोषः भवतु पदार्थदोषः वा भवतु, ओम तत्सत् इति वदनेन ते दोषाः नश्यन्ते इति तत्र तात्पर्यमपि विद्यते। अतः ओम तत्सत् इत्यनेन ब्रह्मणः ज्ञापनं भवति, तथा अत्र पददोषः वा पदार्थदोषः वा यदि यः कोऽपि कृतः तस्यापि नाशः भवति इति आशयेन ओम तत्सत् इति उक्तम् अत्र। तथा एतत् पुनः तत्र सम्पूर्ण भगवद्गीतायाम् उपनिषत्सु च किं तात्पर्यमस्ति इति चेत् तत्र ओम तत्सत् इत्येव तत्र तात्पर्यम्
इत्यपि तत्र उच्यते। अतः ओम तत्सत् इति पृथक् वाक्यम्। तथा किं कुत्र उक्तमस्ति? भगवद्गीतायाम् उक्तमस्ति। इदानीं श्रीमद्भगवद्गीतासु इति शब्दं स्वीकुर्मः। अत्र श्रीमद्भगवद्गीतासु तद् प्रथमं स्वीकुर्मः। तस्य विशेषणानि अन्यानि पदानि भवन्ति। श्रीमद्भगवद्गीतासु तस्य विशेषणम् उपनिषत्सु इति विशेषणं, पुनः ब्रह्मविद्यायाम् इत्यपि विशेषणं, योगशास्त्रे श्रीकृष्णार्जुनसंवादे, एतत् सर्वमपि श्रीमद्भगवद्गीतासु इत्यस्य विशेषणं भवति। अत्र श्रीमद्भगवद्गीताः काः भवन्ति चेत् श्रीमद्भगवद्गीताः उपनिषदः भवन्ति, श्रीमद्भगवद्गीताः ब्रह्मविद्या भवति, श्रीमद्भगवद्गीताः योगशास्त्रं भवति, श्रीमद्भगवद्गीताः श्रीकृष्णार्जुनसंवादः भवति। तथा विशेषणविशेषभावः भवति। अत्र भगवद्गीताः इति अर्थं जानीमः। भगवद्गीता तस्य परिचयं वयं पूर्वं प्राप्तवन्तः। उपनिषदः इति किमर्थं भगवद्गीताः उपनिषदः इति उच्यन्ते? अत्र उपनिषदः अथवा उपनिषदां सारः एव भगवद्गीतायाम् अस्ति इति कारणेन श्रीमद्भगवद्गीता एव उपनिषदः तथा मन्यते। पुनः श्रीमद्भगवद्गीता कीदृशी भवति? अत्र ब्रह्मविद्या अस्ति इति कारणेन ब्रह्मविद्या अपि तस्य विशेषणं भवति। ब्रह्मणः विद्या ब्रह्मविद्या, ब्रह्मविद्या भगवद्गीतायाम् अस्ति इति कारणेन भगवद्गीतायाः विशेषणं ब्रह्मविद्या इत्यपि भवति। अत्र ब्रह्मविद्या तर्हि कथं तत्र गीतायाम् अन्वेति इति चेत् तत्र भगवद्गीतायाः विषयः ब्रह्मविद्या अस्ति इति तथा अन्वयः भवति। पुनः श्रीमद्भगवद्गीता योगशास्त्रम् इत्यपि उच्यते। अत्र योगशास्त्रम् इत्यनेन अत्र ब्रह्मणः ज्ञानप्राप्त्यर्थं विद्यमानं शास्त्रम् इत्यस्मिन् अर्थे अत्र योगशास्त्रम् इति उच्यते। अत्र योगशब्देन अध्यायार्थः न कल्प्यते। अत्र योगः इत्यनेन परमात्मना योगः इत्यस्मिन् अर्थे तत्र योगशास्त्रशब्दः। अतः श्रीमद्भगवद्गीता इत्येतत्तु योगशास्त्रं विद्यते। अत्र पुनः श्रीमद्भगवद्गीता कीदृशी अस्ति? अत्र भगवद्गीता इस् नथिंग बट कॉन्वर्सेशन बिटवीन कृष्ण एंड अर्जुन। अतः श्री कृष्णार्जुन संवादः एव श्रीमद्भगवद्गीता। सो तथा इट्स ऑल द विशेषणम्स फॉर द श्रीमद्भगवद्गीता। पुनः अत्र प्रश्नः भवेत्, श्रीमद्भगवद्गीतासु इति बहुवचनं किमर्थम् इति। अत्र वस्तुतः श्रीमद्भगवद्गीताः इत्यत्र भगवद्गीता इति ग्रन्थः न उक्तः। अत्र भगवद्गीता इत्यनेन अध्यायः उक्तः इति केचन। अतः बहवः अध्यायाः सन्ति इति कारणेन तत्र बहुत्वे श्रीमद्भगवद्गीताः इति उच्यते। अतः श्रीमद्भगवद्गीताः इत्यनेन श्रीमद्भगवद्गीतायाः अध्यायाः इत्यपि अर्थः गम्यते। ते अध्यायाः कीदृशाः भवन्ति? उपनिषत्तुल्याः भवन्ति इत्यनेन कारणेन तत्र बहुवचनत्वम्। अतः श्रीमद्भगवद्गीतासु उपनिषत्सु इति बहुवचनं। पुनः तत्र श्रीमद्भगवद्गीताः इत्यनेन श्रीमद्भगवद्गीतायाः अध्यायाः इति दृष्टम्। तेषु अध्यायेषु अयं प्रथमः अध्यायः। तथा तत्र अन्वयः भवति। श्रीमद्भगवद्गीतासु प्रथमः अध्यायः अयम्। अयं कः अथवा कीदृशः अध्यायः अथवा अस्य अध्यायस्य नाम किम्? अर्जुनविषादयोगः इति प्रथमः अध्यायः श्रीमद्भगवद्गीतासु अस्ति इति भवति। अत्र क्रमशः पश्यामः चेत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगः इति प्रथमः अध्यायः अत्र समाप्यते इति सम्पूर्ण अर्थः भवति। अवगतम् इति मन्ये। अत्र वस्तुतः भ्रमः कुत्र भवेत्? श्रीमद्भगवद्गीता इत्यत्र बहुवचनं किमर्थं? तत्र वस्तुतः अध्यायपर्यायत्वेन तत्र बहुवचनत्वं। तेषु अध्यायेषु अयं प्रथमः अध्यायः अत्र समाप्यते इति ओम तत्सत्। अत्र पुनः ज्ञातव्यम्, अर्जुनविषादयोगः इत्यत्र योगशब्दस्य अर्थः भिन्नः, योगशास्त्रे इत्यत्र योगशब्दस्य अर्थः भिन्नः। तत्र योगशास्त्रे इत्यत्र अथवा ब्रह्मणा योगः तत्र तथा अर्थः भवति।
अत्र अर्जुनविषादयोगः इत्यत्र योगशब्दस्य अर्थः अध्यायः इत्येव अर्थः भवति। अत्र अर्जुनविषादयोगः इत्यत्र अर्जुनस्य विषादः एव प्रधानविषयः वर्तते अस्मिन् अध्याये इत्यस्मिन् अर्थे अर्जुनविषादयोगः। पुनः नाम इत्यनेन वस्तुतः इट् इस् नाट् द मीनिङ्ग् आफ् नेम्। सो नाम इत्येतत्तु पुनः अव्ययमेकं वर्तते। इत्युक्ते तथा अर्थः भवति तस्य। इत्युक्ते इत्यस्मिन् अर्थे नामशब्दः अत्र प्रयुक्तः। अत्र अर्जुनविषादयोगः इत्युक्ते प्रथमाध्यायः। कुत्र? श्रीमद्भगवद्गीतासु प्रथमाध्यायः। किमुच्यते अग्रे? अयम् अध्यायः अत्र समाप्यते इति अर्थः। अत्र बहुधा अत्रापि भ्रमः भवति। अर्जुनविषादयोगः इति अध्यायस्य नाम, अतः अत्र नामशब्दस्य अर्थः नेम् इति वयं स्वीकुर्मः। अध्यायस्य नाम इत्यस्मिन् अर्थे नामशब्दः इति वयं स्वीकुर्मः, तथा अर्थः नास्ति। अत्र इत्युक्ते इत्यस्मिन् अर्थे अत्र नामशब्दः, अत्र अव्ययप्रयोगः। अत्र प्रथमो अध्यायः इत्यत्र वस्तुतः तत्र समासः नास्ति, पृथक् शब्दः एव। प्रथमः अध्यायः इत्येवं तत्र प्रयुक्तः वर्तते। बहुधा अस्माभिः मया बहुधा श्रुतम्। अत्र समासपदत्वेन बहुभिः तत्र अयं शब्दः प्रयुज्यते। कथम्? अत्र यदि समासः भवति तर्हि प्रथमाध्यायः इति भवति, द्वितीयाध्यायः भवति। परन्तु बहुधा मया एतादृशं श्रुतं, प्रथमो अध्याये अथवा द्वितीयो अध्याये तथापि मया श्रुतं। तथा सः प्रयोगः असाधुप्रयोगः। यदि समस्तपदं भवति तर्हि प्रथमाध्याये इति शक्यते। यदि समस्तपदं न भवति तर्हि प्रथमे अध्याये तथैव वक्तव्यम्। बहुधा तथा मया श्रुतम्, अतः अत्र एतत् ज्ञातव्यम्, अत्र समासः नास्ति इति ज्ञातव्यम्। एतेन यत्र कुत्रापि अस्माभिः एतादृशशब्दः प्रयुज्यते तत्र अवधानं करणीयम् अस्माभिः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.